Yeah.
नमामि सर्वज्ञम् पारभावम् नमामि रुद्रं प्रभुमक्षयं तं सर्वं नमामि सर्वं शिरसा नमामि देवं परमव्ययं तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्यं चरमक्षरं तं नमामि चिद्रूपमयेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य नमाभयङ्करं वापि सदा नमामि नमामि दातारमवीप्सितानां नमामि सोमेशमूर्तेः नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्गतीतं नमामि तं पापहरं नमामि नमामि शिवस्य हिते रतं तं नमामि रूपाणि बहूनि दत्ते यो विश्वगुप्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यस्य ददाति सर्वं नमामि दानप्रियमूर्तिः नमामि सोमेश्वरमस्तमं त्वत्स्वतन्त्र उमापतिं विजयं तं नमामि नमामि विगदेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीयमाधवं चन्द्रधरं नमामि नमास्य जादेश पुरन्दर सुरासुरैरर्चित पादपद्म नमामि देवीं भवादनान्तरानामीक्षार्थचित्तमियं नमामि नमाम्यात्म्यजादीशपुरन्दरादि सहस्रेर्चितपादपद्मं नमामि देवी मुखवादनां